हरिः ॐ सहस्रशीर्षा पुरुषस्सहस्राक्षस्सहस्रपात् स भूमि विश्वतो वृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वै यद्भूतै यच्च भव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहति एतावानस्य महिमातोर्जायांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतन्दिवि त्रिपादऊर्ध्व उदयितपुरुषः पुनः ततो विश्वं व्यक्रामत्साशनानशने अभि विराजो विराजोऽधिपुरुषः स जातोऽत्यरिच्यत पश्चाद् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासी दाज्यं ग्रीष्म इद्मशरद्धविः तैयज्ञं बर्हिषिप्रोक्षन् पुरुषै जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद् यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यं वायव्या वायव्यानारण्यान् ग्राम्याश्च ये तस्माद् यज्ञात् सर्वहुतरुचः सामानि जग्निरे छन्दांसि जग्निरे तस्माद्यजुस्तस्माद्जायता तस्मादश्वा अजायन्त एकेचोभयादतः गावोः तस्मात् तस्मात्तस्माज्जाता अजाभयाः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां शूद्रोऽजायत जातश्चक्षो सूर्यो सूर्योऽजायत मुखादिन्द्रश्च अग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तवीक्षं शीर्ष्णौ द्यौ समवर्तता पद्भ्यां भूमिर्दिश्रोत्रात् तथा लोका अकल्पयन् सप्तास्यासन्न परिधयस्त्री सप्त समिधकृताः देवा यद्यज्ञवाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं ह नाकं यत्र पूर्वे साध्याः सन्ति देवाः